गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः गुरु साक्षात परब्रह्म तस्मै श्री गुरवे नमः दशकम् 34 रामायण कथा हनुमत् संगमं वरे गೀರ್वाडैर्र्थ्यमानो दशमुखनिधनम् कोसलेश्वस्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथष्माभृते पायसाग्र्यं तद्भुक्त्या तत् पुरन्ध्रेष्वपि तिसृषु समं जातगर्भासु जातो रामस्त्वं लक्ष्मणेन स्वयमध भरतेनापि शत्रुग्नाम्ना कोदण्डे कौशिकस्य क्रतुवरममितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्दाध्वकेद नृणां प्राणाय बाणैर्मुनिवचनबला ताडकां पाडयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देव सिताश्रमाख्यं मारीचं द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्न पधि पदरजसा प्राप्य वैदेहगेहं भिन्दानश्चान्द्रचूडं धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्ञं प्रादिष्टधास्त्वं त्रिभिरपि च समं भ्रातृवीरै सदारैः आरुन्धाने रुषान्धे भृगुकुलतिलके सङ्क्रमय्यस्वतेजो या ते यातोऽस्य योध्यां सुखमिह निवसन् कान्दया कान्दमूर्ते शत्रुघ्नेनैकदाधो गतवदि भरते तादारब्धोऽभिषेकस्तव किल विहत केकयाधीशपुत्र्या तादोक्त्या यागुकामो वनमनुजवधो संयुदश्चाबधारः पौरानारुध्यमार्गे गुहनिलयगदस्त्वं जडाचीरधारी वासं गङ्गामधिपदवि गङ्गामधिपदवी पुनस्तं भरद्वाजमारान्नत्वा तद्वाक्यहितो रतिसुखमवसश्चित्रकूडे गिरेन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरदमुखात् स्वर्गयातं स्वतातं तत्त्वो दत्त्वाम्बु तस्मै निदधित भरते पादुका मेदिनीं च अत्रिं नत्वाध गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तावसेभ्यः प्रत्यश्रौषि प्रियैषी तदनुचमुनिना मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चा विदत्ते पथि पितृसुहृदं वीक्ष्य भूयो जडायु मोदाद्गोदा परिरमसि पुरा पञ्चवट्यां वधूत्या प्राप्ताय शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रं विसृज्य प्रबलतमनुषा तेन निर्लून सा दुष्टचित्तं घरमभिपतितं दूषणं च त्रिमूर्धं व्याहिंसीराशरानप्ययुधं समधितां तत्क्षणा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारी च मायासारङ्गम् सारसाक्ष्या स्प्रहितमनुगद प्रावधीर्बाणखातं तन्माया रावणस्ता रावणस्तामहर्षीत् तेनार्तोऽपि त्वमन्दः किमपि मुदमधास्तद्वथोपायलाभात् भूयस्तन्वी विजिन्वन्न हृद दशमुखस्त्वद्वधू मद्वधेनेत्युक्त्वा या ते जडायौ दिवमधः सुहृदः प्रातनो प्रेतकार्यं गृह्णानन्दं कबन्धं जघनिध शबरीं प्रेक्षपं वा त्वं सम्प्राप्तो दृशमुदिदमना पाहि वातालयेश